ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीसाद्यास्तु मनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तं नमामि गजाननं शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमणीयविग्रहं पारिजातधर्मूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये सिंहवीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयो वायुव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रियमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओं जटिलं चेरवसनं प्राञ्जलिं पतितं भुवि ददर्श रामो दुर्दर्शं युगान्ते भास्करं यथा कथंचिदभिविज्ञाय विवर्णवदनं कृशं भ्रातरं भरतं रामः परिजग्राह बाहुना आघ्राय रामस्तं मूर्ध्नि परिष्वज्य च राघवः अंके भरतमारोप्य पर्यपृच्छत् समाहितः क्वनु ते भूत्पिता तात यदरण्यं त्वमागतः न हि त्वं जीवतस्तस्य वनमागन्तुमर्हसि शिरस्य बत पश्यामि दूरात् भरतमागतं दुष्प्रतीकमरण्येऽस्मिन् किं तात वनमागतः कच्चिदारयते तात राजा यत्त्वमिहागतः कच्चिन्नद्दीनः सहसा राजा लोकान्तरं गतः कच्चित् सौम्य न ते राज्यं भ्रष्टं बालस्य शाश्वतं कच्चित् शुश्रूषसे तात पितरं सत्यविक्रमं कच्चिद्दशरथो राजा कुशली सत्यसंगरः राजसूयाश्वमेधानाम् आहर्ता धर्मनिश्चयः न कश्चित् ब्राह्मणो विद्वान् धर्मनित्यो महाद्युतिः इक्ष्वाकूणामुपाध्यायो यथावत्तात पूज्यते सा तात कच्चित् कौसल्या सुमित्रा च प्रजापति सुखिनी कच्चिदार्या च देवी नन्दति कैकेयी कच्चिद्विनयनं पन्नः कुलपुत्रो बहुश्रुतः अनुसूयु रणुद्रष्टा सत्कृतस्ते पुरोहितः कच्चिदग्निषु ते युक्तो विधिज्ञो मतिमान् ऋजुः हुतञ्च होष्यमानञ्च काले वेदयते सदा कच्चिद्देवान् पितॄन् मातॄः गुरून् पितृसमानपि वृद्धांश्च तात वैद्यांश्च ब्राह्मणानांश्चाभिमन्यते ईश्वस्त्रवरसम्पन्नम् अर्धशास्त्रविशारदं सुधन्वानमुपाध्यायं कच्चित्त्वं तात मन्यसे कच्चिदात्मसमासूराः श्रुतवन्तो जितेन्द्रियाः कुलीनाश्चेङ्गितज्ञाश्च कृतास्ते तात मन्त्रिणः मन्त्रो विजयमूलं हि राज्ञां भवति राघव सुसंवृतो मन्त्रधरैः अमात्यैः शास्त्रकोविदैः कच्चिन्निद्रावसं नैषीः कच्चित्काले प्रबुध्यसे कच्चिच्चापर रात्रेषु चिन्तयस्यर्धनैपुणं कच्चिन्मन्त्रयसेनैकः कच्चिन्न बहुभिः सह कच्चित्ते मन्त्रितो मन्त्रो राष्ट्रं न परिधावति कच्चिदर्थं विनिश्चित्य लघुमूलं महोदयं क्षिप्रमारभसे कर्तुं न दीर्घयसि राघव कच्चित्ते सुकृतान्येव कृतरूपाणि वा पुनः
विदुस्ते सर्वकार्याणि न कर्तव्यानि पार्थिवाः कच्चिन्न तर्कैर्युक्त्वा वा ये चाप्यपरिकीर्तिताः त्वया वा तव वामात्यैः बुध्यते तात मन्त्रितं कच्चित् सहस्रान् मूर्खाणाम् एकमिच्छसि पंडितं पंडितो ह्यर्धकृच्छ्रेषु कुर्यान्निःश्रेयसं महत् सहस्राण्यपि मूर्खाणां यद्युपास्ते महीपतिः अथवाप्ययुतान्येव नास्ति तेषु महायता एकोऽप्यमात्यो मेधावी शूरो दक्षो विचक्षणः राजानं राजपुत्रं वा प्रापयेन्महतीं श्रियं कच्चिन्मुख्या महत्स्वेव मध्यमेषु च मध्यमाः जगन्यास्तु जगन्येषु भृत्याः कर्मसु योजिताः अमात्यान् उपधातीतान् पितृपैतामहान् शुचीन् श्रेष्ठान् श्रेष्ठेषु कच्चित्त्वं नियोजयपि कर्मसु कच्चिन्नोग्रेण दण्डेन वृषमुद्वेजितव्रजं राष्ट्रं तवानुजानन्ति मन्त्रिणः कैकेयीसुता कच्चित्त्वां नावजानन्ति याजकाः पतितं यथा उग्रप्रतिग्रहीतारं कामयानमिव स्त्रियः उपायकुशलं वैद्यं भृत्यसन्दूषणे रतं शूरमैश्वर्यकामं च यो नहन्ति सबध्यते कच्चिद्दृष्टश्च शूरश्च मतिमान् धृतिमान् शुचिः कुलीनश्चानुरक्तश्च दक्षः सेनापतिः कृतः बलवन्तश्च कच्चित्ते मुख्या युद्धविशारदाः दृष्टापदाना विक्रान्ताः त्वया सत्कृत्यमानिताः कच्चिद्बलस्य भक्तं च वेतनं च यथोचितं सम्प्राप्तकालं दातव्यं ददासि न विलम्बसे कालातिक्रमाणाश्चैव भक्तवेतनयोद्भृताः भर्तुः कुप्यन्ति तुष्यन्ति नोनर्धस्सु महान् स्मृतः कच्चित् सर्वेऽनुरक्तास्त्वां कुलपुत्रा प्रधानतः कच्चित् प्राणांस्तवार्देषु सन्त्यजन्ति समाहिताः कच्चित् ज्ञानपदो विद्वान् दक्षिणः प्रतिभानवान् यथोक्तवादी दूतस्ते कृतो भरतपण्डितः कच्चिदष्टादशान्येषु स्वपक्षेदश पञ्च च त्रिभिस्त्रिभिरविज्ञातैः वेत्सि तीर्थानि चारकैः कच्चिद्व्यपास्तानहितान्न प्रतियातांश्च सर्वदा दुर्बलान् नवज्ञाय वर्तस्ते रिपुसूदना कच्चिन्न लोकायतिकान् ब्राह्मणांस्तात सेवसे अनर्धकुशलाः ह्येते बालाः पण्डितमानिवः धर्मशास्त्रेषु मुख्येषु विद्यमानेषु दुर्बुधाः बुद्धिमान् वीक्षकीं प्राप्य निरर्धं प्रवदन्ति ते वीरैरध्युषितां पूर्वम् अस्माकं तात पूर्वकैः सत्यनामां दृढद्वारां हस्त्यस्वरथसङ्कुलां ब्राह्मणैः क्षत्रियैर्वैश्यैः स्वकर्म निरतैः सदा जितेन्द्रियैर्महोत्साहैः वृतामात्यैः सहस्रशः प्रासादैर्विविधाकारैः वृतां वैद्यजनाकुलां कच्चित् सुमुदितां स्फीताम् अयोध्यां परिरक्षसि कच्चिच्चैत्यसदैर्जुष्टः सुनिविष्टजनाकुलः देवस्थानैः प्रपाभिश्च तटाकैश्चोपशोभितः प्रहृष्टनरनारीकः समाजोत्सवशोभितः सुकृष्टसीमा पशुमान् हिंसाभिः परिवर्जितः अदेव मातृको रम्यः स्वापदैः परिवर्जितः परित्यक्तो भयैः सर्वैः कनिभिश्चोपशोभितः विवर्जितो नरैः पापैः मम पूर्व्यैः सुरक्षितः कच्चिज्जनपदस्फीतः सुखं वसति राघव कच्चित्ते दयिताः सर्वे कृषिगोरक्षजीविनः वार्तायां संसृतस्तात लोको हि सुखमेधते तेषां गुप्तिपरिहारे कच्चित्ते भरणं कृतं रक्ष्या हि राज्ञा धर्मेण सर्वे विषयवासिनः कच्चिस्त्रिय सान्त्वयसि कच्चित्तात्स सुरक्षिताः कच्चिन्न श्रद्धदास्यासां कच्चिद्गुह्यं न भाषसे कच्चिन्नागवनं गुप्तं कच्चित्ते सन्ति धेनुकाः
कच्चिन्न गणिकास्वानां कुञ्जराणां च तृप्यसि कच्चिद्दर्शयसे नित्यं मनुष्याणां विभूषितम् उत्थायोत्थाय पूर्वाह्ने राजपुत्रमहापथे कच्चिन्न सर्वे कर्मान्ता प्रत्यक्षास्ते विशङ्कया सर्वे वा पुनरुत्सृष्टा मध्यमेवात्र कारणम् कच्चित् सर्वाणि दुर्गाणि धनधान्यायुधोदकैः यन्त्रैश्च परिपूर्णानि तथा शिल्पिधनुर्धरैः आयस्ते विपुलः कच्चित् कच्चिदल्पतरो व्ययः अपात्रेषु न ते कच्चित् शोको गच्छति राघव देवतार्धे च पितृर्धे ब्राह्मणाभ्यागतेषु च योधेषु मित्रवर्गेषु कच्चित् गच्छति ते व्ययः कच्चिदार्यो विशुद्धात्मा क्षारितश्चोरकर्मणा अपृष्टशास्त्रकुशलैः न लोभाद्वध्यते शुचिः गृहीतश्चैव पृष्टश्च काले दृष्टः स कारणः कच्चिन्नमुच्यते चोरो धनलोभान्नरर्षभ व्यसने कच्चिदाढ्यश्च दुर्गतश्च च राघव अर्धं विरागाः पश्यन्ति तव मात्या बहुश्रुताः यानि विद्याभिशस्तानां पतन्त्यस्त्राणि राघव तानि पुत्रान् वसून् घ्नन्ति प्रीत्यर्थमनुशासनतः कच्चिद्वृद्धांश्च बालांश्च वैद्यमुख्यांश्च राघव दानेन मनसा वाचा त्रिभिरेतैर्भूषसे कच्चिद्गुरूंश्च वृद्धांश्च तापसान् देवताधितीन् दैत्यैत्यांश्च सर्वान् सिद्धार्थान् ब्राह्मणांश्च नमस्यसि कच्चिद्धर्धेन वा धर्मम् अर्धं धर्मेण वा पुनः उभौ वा प्रीतिलोभेन कामेन च न बाधसे कच्चिदर्धं च धर्मं च कामं च चेदां वरा विभज्य काले कालज्ञा सर्वान् वरद सेवसे कच्चित्ते ब्राह्मणाः सर्वशास्त्रार्थकोविदाः असंसंते महाप्राज्ञा पौरजानपदैः सह नास्तिक्यमनृतं क्रोधं प्रमादं दीर्घसूत्रताम् अदर्शनं ज्ञानवताम् आलस्यं पञ्चवृत्तिताम् एकचिन्तनमर्दानाम् अनर्धज्ञैश्च मन्त्रणं निश्चितानामनारम्भं मन्त्रस्य परिरक्षणम् मंगलस्य प्रयोगं च प्रत्युत्थानं च सर्वतः कच्चित्त्वं वर्जयस्येतान् राजदोषांश्चतुर्दश दश पंच चतुर्वर्गान् सप्तवर्गं च तत्त्वतः अष्टवर्गं त्रिवर्गं च विद्यास्त्रिस्रश्च राघव इन्द्रियाणां जयं बुद्ध्वा षाड्गुण्यं दैवमानुषम् कृत्यं विंशतिवर्गं च तथा प्रकृतिमण्डलं यात्रादण्डविधानं च द्वियोनिसन्धिविग्रहौ कच्चिद्देवान् प्राज्ञा यदा वदनु मन्यसे मन्त्रिभिस्त्वं यथोदिष्टैः चतुर्भिस्त्रिभिरेव वा कच्चित् समस्तैर्व्यस्त्यैश्च मन्त्रं मन्त्रयसेमिधाः कच्चित्ते सफला वेदाः कच्चित्ते सफला क्रियाः कच्चित्ते फलास्धाराः कच्चित्ते सफलं श्रुतं कच्चिदेशैव ते बुद्धिः यथोक्ता मम राघव आयुष्या च यशस्या च धर्मकामार्थसंहिताः यां वृत्तिं वर्तते तातो यां च नः प्रपितामहः तां वृत्तिं वर्तते कच्चित् या च सत्त्वथगा शुभा कच्चित् स्वादुकृतं बोध्यं एको नास्नासि राघव कच्चिदांसं समानेभ्यो मित्रेभ्यः संप्रयच्छसि राजा तु धर्मेण हि पालयत्वा महामतिर्दण्डधर प्रजानाम् अवाप्य कृत्स्नां वसुधां यदावत् यतश्च्युतः स्वर्गमुपैति विद्वान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे सप्ततमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम्।
చరితం రఘునాథస్య శతకోటిప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం శృణ్వన్ రామాయణం భక్త్యా యఃపాదం పదమేవ వా సయాతి బ్రహ్మణస్థానం బ్రహ్మణా పూజ్యతే సదా రామాయ రామభద్రాయ రామచంద్రాయ వేధసే రఘునాథాయ నాథాయ సీతాయాః పతయే నమః మంగళం కోసలేంద్రాయ మానీయ గుణాబ్ధయే చక్రవర్తితనూజాయ సార్వభౌమాయ మంగళం వేదాంతవేద్యాయ మేఘశ్యామలమూర్తయే పుంసాం మోహనరూపాయ పుణ్యశ్లోకాయ మంగళం విశ్వామిత్రాంతరంగాయ మిథిలానగరీపతే భాగ్యానాం పరిపాకాయ భవ్యరూపాయ మంగళం పితృభక్తాయ సతతం భ్రాతృభిः సహ సీతయా నందితాఖిలలోకాయ రామభద్రాయ మంగళం చక్తసాకేతవాసాయ చిత్రకూటవిహారిణే సేవ్యాయ సర్వయమినాం ధీరోదారాయ మంగళం సౌమిత్రినాథ చాణక్యా శాపబాణాసిధారిణే సంసేవ్యా సదా భక్త్యా స్వామినే మమ మంగళం దండకారణ్యవాసాయ ఖండితామరశత్రవే గృధ్రరాజాయ భక్తాయ ముక్తిదాయాస్తు మంగళం సాదరం శబరీదత్త ఫలమూలాభిలాషినే సౌలభ్య పరిపూర్ణాయ సత్వోద్రిక్తాయ మంగళం హనుమత్సమవేదాయ హరీశాభీష్టదాయినే వాలిప్రమదనాయాస్తు మహాధీరాయ మంగళం శ్రీమతే రఘువీరాయ సేతూల్లంఘిత సింధవే చితరాక్షసరాజాయ రణధీరాయ మంగళం ఆసాద్య నగరీం దివ్యామభిషిక్తాయ సీతయా రాజాధిరాజరాజాయ రామభద్రాయ మంగళం మంగళాశాసనపరైః మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి యదక్షరపదభ్రష్టం మాత్రాహీనం చ యద్భవేత్ తత్సర్వం క్షమ్యతాం దేవ శ్రీరాఘవ నమోస్తుతే ఆత్మాత్మం క్షితిజామతిః ప్రాణాః శరీరం గృహం పూజాతే విషయోపభోగరచనా నిద్రా సమాధిస్థితిః సంచారః పదయో ప్రదక్షిణ విధి స్తోత్రాన్ని సర్వాగ్రో యద్యత్ కర్మ కరోమి తత్తదఖిలం రామాస్తు తే పూజనం యత్ఫలం రామచంద్రార్పణమస్తు సర్వే జనా సుఖినో భవంతు